नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीं विधिनिमन्त्रणामन्त्रणाधीष्टसम्प्रश्नप्रार्थनेषु लिङ् इति सूत्रेण विधिलिङ्लकारः विधीयते। आन्सर्। तत्र विधिः नाम प्रेरणं, भृत्यादेः निकृष्टस्य प्रेरणम्। उदाहरणं यथा भवान् वस्त्रं क्षालयेत्। वयं भृत्यस्य कर्मकरस्य कृते वदामः वस्त्रं क्षालयेत् इति। तत् विधिः, भवता वस्त्रं प्रक्षालनीयमेव, तदद्य कार्यं भवता। निमन्त्रणं नाम नियोगकरणम्। आवश्यके श्राद्धभोजनादौ दौहित्रादेः प्रवर्तनं। दौहित्रादेः पितामहस्य पितामह्याः श्राद्धे नियोगकरणं नाम तत्र अवश्यं तस्य प्रवर्तनं। तत् क्रियते चेदेव पुण्योत्पत्तिः, न चेत् न। यथा इह श्राद्धे भवान् भुञ्जीत इति। आमन्त्रणं कामचारानुज्ञा। कामचारानुज्ञा इत्युक्ते यथेच्छं करोतु, यथेच्छं क्रियताम् इति। भवान् विवाहार्थम् आगच्छति चेदपि विवाहः चलति, नागच्छति चेदपि विवाहः चलत्येव। आमन्त्रणनिमन्त्रणयोः अयं भेदः। निमन्त्रणं तत्र निमन्त्रणं कृतं चेत् अवश्यं गन्तव्यमेव। भवान् न गच्छति चेत् तत् कार्यं न सेत्स्यति। आमन्त्रणे तथा न, भवता आगन्तव्यम् इति अस्माकम् इच्छा वर्तते, भवान् नागच्छति चेदपि तत् कार्यं चलति। अधीष्टः सत्कारपूर्वको व्यापारः। यथा अध्यापकाय वयं कथयामः, मम पुत्रः वर्तते माणवकः, तस्मै पाठनं कर्तव्यं, माणवकं भवान् अध्यापयेत्। तर्हि सः अध्यापकः स्वयम् आगत्य पाठयति वा? न, किञ्चित् आदौ तस्मै फलादिकं दत्वा किञ्चित् सत्कारः कर्तव्यः। तदानीं सः अस्तु अहं पाठयामि माणवकाय इति अङ्गीकरोति। सम्प्रश्नः इदं कार्यं न वा इति विचार्य निर्धारणं सम्प्रश्नः। एतत् कार्यं किं भो व्याकरणं भवान् अधीयीत, भवता व्याकरणाध्ययनं कृतं वा इति। इदं कार्यं व्याकरणाध्ययनरूपकार्यं न वा इति, कृतं वा न वा इति विचार्य निर्धारणम्। एतत् प्रूफ् रीडिङ्ग् कर्तुम् अहं शक्नोमि, तेन व्याकरणं सम्यक् अधीतं चेत् एतत् कार्यं तस्मै दातुं शक्नोमि। तदानीम् एवं प्रश्नः प्रष्टव्यः, किं भोः व्याकरणं भवान् अधीयीत इति। अग्रे प्रार्थनं नाम याचना। यथा अन्नं मे दद्यात्। भिक्षार्थं वयं गच्छामः, तदानीं किं क्रियते? अन्नं मे दद्यात् इति एवं याचना क्रियते, तदेव प्रार्थनं, कृपया ददातु इति। अत्र इदानीं भू विधिलिङ्, भू लु अनुबन्धलोपे भूलु इति जातं। लस्य इत्यधिकृत्य तिप्तश्च इत्यनेन तिप् इति आदेशः, भू ति इति जातम्। इदानीम् अयं ति तिंशित् सार्वधातुकम् इत्यनेन अस्य सार्वधातुकसंज्ञा। भूलिङ् विधिनिमन्त्रणामन्त्रणाधीष्टसम्प्रश्नप्रार्थनेषु लिङ् इति सूत्रेण लिङ्लकारः अनुबन्धलोपे भूलु इति जाते। लस्य इत्यधिकृत्य तिप्तश्च इति सूत्रेण तिप् इति प्रत्ययः, अयं पित् हलन्त्यं तस्य लोपः, भूति इति जातम्। इदानीं तिंशित् सार्वधातुकम् इत्यनेन ति इत्यस्य सार्वधातुकसंज्ञा, कर्तरिषप् इत्यनेन शप् विकरणप्रत्ययः, भू शप् ति इति जातम्। इदानीम् अयं शित्, शु इत्यस्य सः शित्, अयम् अकारः शित्, अतः पुनः तिंशित् सार्वधातुकम् इत्यनेन अस्य सार्वधातुकसंज्ञायां सार्वधातुकार्धधातुकयोः इगन्तस्य अङ्गस्य गुणः स्यात्, सार्वधातुके अर्धधातुके च परे इति गुणः। भो अति एचोयवायावः इति अवादेशः, भव अति इति जाते। इदानीम् इतश्च, ङितो ङितश्चतुर्णाम् इतो लस्य इतो लोपः स्यात् इति इकारस्य लोपः, भवतु इति जातं, भवतु इति जाते। इदानीं तु इत्यस्य यासुटागमः वक्तव्यः, तदर्थं सूत्रमाह यासुट् परस्मैपदेषु उदात्तोङ् इच्च इति। यासुट् परस्मैपदेषु उदात्तोङ् इच्च, यासुट् परस्मैपदेषु उदात्तः ङित् च इति पदच्छेदः। पञ्चपदात्मकम् इदं सूत्रम्। अस्मिन् सूत्रे पञ्चपदानि सन्ति। यासुट् इति प्रथमा विभक्ति एकवचनं,
विधीयमानम् अनेन सूत्रेण यासुट् आगमः विधीयते। परस्मैपदेषु इति सप्तमी विभक्ति एकवचनं। परस्मैपदं परस्मैपद इति शब्दः परस्मैपदेषु इति सप्तमी बहुवचनं। मया एकवचनम् इति लिखितं बहुवचनम्। उदात्तः इति उदात्त इति शब्दस्य प्रथमा विभक्ति एकवचनं। ङित् इति शब्दस्य प्रथमा विभक्ति एकवचनम्। एतदपि अनेन सूत्रेण विधीयते। यासुटागमः विधीयते। यासुटागमस्य ङित्वञ्च विधीयते। ङु इत्यस्य सह ङित् च इति अव्ययं जानीमः एव। परस्मैपदम् इति परस्मैपदं तेषु परस्मैपदेषु। अत्र लिङ्गस्य युट् इति सूत्रात् लिङ्गः इति अनुवर्तते। लिङ्गः इति षष्ठ्यन्तं पदम् अनुवर्तते। एवञ्च यासुट् परस्मैपदेषु उदात्तुम् इच्च इति सूत्रस्य अर्थः इत्थं फलति। लिङ्गः परस्मैपदानां यासुटागमः स्यात् स च उदात्तुम् इच्च। अत्र यासुट् इति आगमः विधीयते अनेन सूत्रेण। अयं यासुट् ङित् अपि भवति। ङ इत्यस्य स ङित्। यद्यपि अत्र यासुट् इत्यत्र ङित्वं नास्ति अनेन सूत्रेण अतिदिश्यते। एतत् सूत्रं यासुटागमविधायकमपि सूत्रम्। एवं यासुटः ङित्व अतिदेशविधायकमपि इदं सूत्रम्। उदात्तोऽपि अनेन सूत्रेण विधीयते। एवञ्च किं जातं भव यासुट् तु इति जातं। यासुट् इत्यत्र टकारस्य यासुट् इत्यत्र टकारस्य हलन्त्यम् उकारस्य उपदेशे अजनुनासिकेत् इत्यनेन इत्संज्ञालोपः अनुबन्धलोपः भव यास् तु इति जातं। भव यास् तु इति स्थिते इदानीं यास् इति सकारस्य लोपः वक्तव्यः। स च लोपः लिङ्गस्य लोपो अनन्त्यस्य इति सूत्रेण विधीयते। अतः तत्सूत्रमारभ्यते लिङ्गस्य लोपो अनन्त्यस्य इति। लिङ्गः स लोपः अनन्त्यस्य इति पदच्छेदः चतुष्पदात्मकं सूत्रम्। लिङ्गः इति लिङ् इति शब्दस्य षष्ठी विभक्ति एकवचनं। स इति लुप्तषष्ठ्यन्तं पदं। यद्यपि सस्य इति वक्तव्यमासीत् तेन स इति उक्तं पाणिनिना। लोपः इति प्रथमा विभक्ति एकवचनं। लोप इति शब्दस्य अनेन सूत्रेण लोपः विधीयते। सकारस्य लोपः विधीयते। अनन्त्यस्य इति षष्ठी विभक्ति एकवचनम्। अनन्त्य इति शब्दस्य सस्य लोपः सलोपः इति षष्ठी तत्पुरुषसमासः न। अत्र स इति सस्य इति षष्ठे विभक्त्यन्तस्य लोपः कृतः। अन्ते भवः अन्त्यः न अन्त्यः अनन्त्यः तस्य अनन्त्यस्य। रुदादिभ्यः सार्वधातुके इति सूत्रात् सार्वधातुके इति पदं षष्ठी विभक्त्यन्ततया विपरिणमय्य अनुवर्तते। सार्वधातुकस्य इति। सार्वधातुकस्य तच्च लिङ्गः इत्यत्र अन्वेति। सार्वधातुकस्य इति पदं लिङ्गः इत्यत्र अन्वेति। एवञ्च सार्वधातुकलिङ्गः अनन्त्यस्य सस्य लोपः स्यात् इति अनेन सूत्रेण सलोपः विधीयते। एवञ्च पश्यतु अत्र भव यास् तु इति स्थिते लिङ्गस्य लोपोऽनन्त्यस्य इति सकारस्य लोपः। लोपे जाते भव या तु इति जातम्। एवं स्थिते इदानीं या इत्यस्य अतो येयः इति सूत्रेण या इत्यस्य इय् इति आदेशः भवति। तर्हि अतो येयः इति सूत्रेण किं विधीयते तस्य कः अर्थः इत्यादिकं सम्प्रति पश्यामः। अतो येयः अतः या इयः इति पदच्छेदः त्रिपदं सूत्रम्। अतः इति अत् इति शब्दस्य पञ्चमी विभक्ति एकवचनम्। अतः इति अत् इति शब्दस्य पञ्चमी विभक्ति एकवचनं। या इति लुप्तषष्ठ्यन्तं पृथक् पदं। येयः इत्यत्र या इयः इति पदच्छेदः यः अतो यः इयः इति वक्तव्यमासीत् पाणिनिना। यः इति या इत्यस्य षष्ठी विभक्ति एकवचने भवति। किन्तु पाणिनिना किमुक्तम् अतो या इयः तत्र गुणे येयः इति जातम्। अतः या इति लुप्तषष्ठ्यन्तं पृथक् पदम् इति वक्तव्यम्। इयः इति इय इति शब्दस्य प्रथमा विभक्ति एकवचनं विधीयमानम्। इय इति यकारोत्तरवर्ति अकारः यः वर्तते सः उच्चारणार्थकः। यद्यपि अतो येय् इति वक्तव्यमासीत्
अतो येय इति उच्यते चेत् सकारे परे पुनः यकारस्य लोपः भवति। बहु व्याख्यानं कर्तव्यं भवति। एतदपेक्षया यकारोत्तरवर्ती अकारः उच्चारणार्थकः स्थापनीयः अतो येयः इति सूत्रं निर्मातव्यम्। एवञ्च सूत्रार्थः अतः परस्य सार्वधातुकावयवस्य यास् इत्यस्य इय् स्यात् इति। अतः परस्य अतः इति पञ्चमी अतः तस्मात् इत्युत्तरस्य इति परिभाषा उपतिष्ठते। अतः परस्य सार्वधातुकावयवस्य अत्र रुदादिभ्यः सार्वधातुके इति सूत्रात् सार्वधातुके इति पदं षष्ठ्यन्ततया विपरिणम्यते। अत्र अस्ति रुदादिभ्यः सार्वधातुके सूत्रात् सार्वधातुके इति षष्ठ्यन्ततया विपरिणमय अनुवर्तते। अतः परस्य सार्वधातुकस्य अवयवषष्ठी इयम्। अतः सार्वधातुकावयवस्य इति अर्थः आगतः। अतः परस्य सार्वधातुकावयवस्य यास् इत्यस्य इय् स्यात् इति। एवञ्च किं जातं या इत्यस्य अतो येयः इति सूत्रेण इय् इति आदेशः भव इय् तु इति अस्ति। एवं स्थिते इदानीम् अस्य यकारस्य लोपः वक्तव्यः। लोपो व्योर्वलि इति सूत्रेण। अतः लोपविधायकं सूत्रमः लोपो व्योर्वलि। लोपः व्योः वलि इति पदच्छेदः त्रिपदं सूत्रम्। अनेन सूत्रेण लोपः विधीयते। लोपः इति प्रथमा विभक्ति एकवचनं लोप इति शब्दः विधीयमानं। व्योः इति षष्ठी विभक्ति द्विवचनं। व्यु इति शब्दस्य षष्ठी विभक्ति द्विवचनं। वल् नाम प्रत्याहारः। वयं जानीमः हयवरट् लण् ञमगणनम् इति य व्यञ्जनं विहाय अन्ये सर्वे व्यञ्जनवर्णाः वल् प्रत्याहारे अन्तर्भवन्ति। वलि इति सप्तमी विभक्ति एकवचनं। वुच युच व्यौ तयोः व्योः इति चार्थे द्वन्द्वः इति सूत्रेण इतरेतर योगद्वन्द्वसमासः। एवञ्च सूत्रार्थः वकारयकारयोः लोपः स्यात् वलि स्याद्वलि। यकारवकारयोः लोपः स्यात् वलि इति। अत्र पश्यतु वल् अत्र तकारः अस्ति। अतः वल् तकारे वल् प्रत्याहारघटकीभूत तकारे परे यकारवकारयोः लोपः स्यात्। अस्ति खलु अत्र यकारः। अतः तस्य लोपः। लोपे भव इ तु इति जातम्। इदानीम् आद्गुणः इति सूत्रेण अकार इकारयोः गुणः। अकारस्य कण्ठस्थानम् इकारस्य तालुस्थानम्। अतः गुणः एदैतोः कण्ठतालु इत्यनेन गुणसंज्ञकः एकारः भवति। एकारे भवेत् इति रूपं सिद्ध्यति। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीं। गृहकार्यं विधिनिमन्त्रणामन्त्रणाधीष्ट इत्यादि सूत्रं प्रपूर्य एकैकम् उदाहरणं प्रदर्शयेत। लिङ्गस्सलोपो अनन्त्यस्य इति सूत्रेण किं विधीयते? अतो येयः इति कतिपदात्मकं सूत्रं पदच्छेदं कुरुत। यकारवकारयोः वल् प्रत्याहारे परे लोपविधायकं सूत्रं किम्? भवेत् इति रूपं साधयत।